सर्वादौ संयोजकान् सहृदयान् शाब्दिकोत्तमान् आचार्यान् यदुवीर स्वरूप शास्त्रिवर्यान् नमस्कृत्य ये च अत्र शोधार्थिनः सन्ति अथवा शोधाध्येतारः सन्ति तान् आपृच्छ्य एवं दरभंगा विश्वविद्यालयेन संबद्धाः ये केपि आचार्याः उपाचार्याः सहायकाचार्याः सन्ति तान् सर्वान् नमस्कृत्य च मदर्थं यो विषयः प्रदत्तः अनुसंधानाय विषयचयन अध्याय विभजन भूमिका लेखन प्रविधयः इति यः विषयः प्रदत्तः वर्तते तं विषयं स्वीकृत्य यथाशक्ति यथाशीघ्रं विवरीतुम् उत्सहे। समयाभावोऽपि वर्तते, केवलम् एकघण्टात्मकः कालः इति आचार्यैः उक्तमस्ति, परन्तु तन्मध्ये एव समापयितुं नाहं प्रभवामि इति आदौ विज्ञापयामि। यदि मध्ये क्वचित् सन्देहः भवति भवन्तः विलिख्य स्थापयन्तु अथवा क्वचित् प्रष्टुमपि शक्नुवन्ति, परन्तु मध्ये विच्छेदः भवेत्, अतः अन्ते एव वयं प्रश्नोत्तर सत्रमेकं लघ्वीं वा सञ्चालयिष्यामः। इदानीं प्रथमपुटे मया पीपीटी रूपेण निर्मितमस्ति। महोदय अग्रे गच्छन्तु। नेक्स्ट स्लाइड महोदय। आमाम्। इदानीं वयं जानीमः अनुसन्धानार्थं विषयस्य चयनं कर्तव्यं वर्तते। अनुसन्धानार्थं विषयस्य चयनम् इत्युक्ते अत्यन्तं कठिनं कार्यं वयं सर्वे जानीमः, परन्तु कीदृक्षः विषयः चेतव्यः इति यत् कार्यं वर्तते अथवा यत् चिन्तनं वर्तते तत्तु चातुर्यमूलं भवति। शोधप्रविधेः ज्ञानाभावे आम्लद्राक्षाफलायते शोधकार्यम्। हिंदी में हम कहते हैं अंगूर कट्ठा है। जब हम टॉपिक नहीं ढूंढ पाते हैं तब कहते हैं अरे ये तो इति। नाम अस्माकं अनुसंधान विषयकं ज्ञानमेव सुयोग्यस्य सार्थकस्य दलशः विश्लेषयितुं शक्यस्य च शीर्षकस्य चयने हेतुः। अतः शोधप्रविधेः ज्ञानं नितराम् अपेक्षते। अतएव षाण्मासिकः पाठ्यक्रमः वार्षिकः पाठ्यक्रमः परिकल्पितः वर्तते। अत्रापि प्रायः 50 संख्याकाः विद्वांसः भवतः उद्बोधितवन्तः, उद्बोधयिष्यन्ति च। अतः श्रद्धया शृण्वन्तु। अग्रे अहं कथं विषयचयनं कर्तव्यम् इत्यत्र अग्रेपि वदिष्यामि। अग्रिम स्लाइड मध्ये तत्र के बिन्दवः भवेयुः इति। सामान्यतः वयं यदा चयनं कुर्मः शोधशीर्षकं यद् भवति टाइटल इति उच्यते। अस्माभिः शिक्षाशास्त्रे शोधसमस्या इत्येव प्रयोगः क्रियते। यहाँ पर अलग अलग शास्त्र के होंगे, सिर्फ साहित्य के नहीं है, या तो शिक्षा शास्त्र के नहीं है, दर्शन के है, व्याकरण के होंगे। तो शीर्षक जब हम चुनते हैं या समस्या को हम चुनते हैं तब वो ऐसा ना हो, चर्वित चर्वण जैसा न रहे शीर्षक। शोध शीर्षकम चर्वित चर्वणोपमं न स्यात्। कालिदासीये काव्ये प्रकृतेः वर्णनम, कालिदासीयं वैज्ञानिकं चातुर्यम्। एवं एतादृशेषु विषयेषु अथवा एतादृशेषु शीर्षकेषु प्रायः कस्यापि परीक्षकस्य रुचिः न भवति। यतः सहस्राधिकाः एतादृशेषु शीर्षकेषु अथवा विषयेषु अनुसन्धानकार्याणि कृतवन्तः। अहं कालिदासं त्यजन्तु इति न वदामि, परन्तु अस्माभिः तादृशं किञ्चन शीर्षकं चेतव्यं भवति यच्च इतः पूर्वं पूर्वसूरिभिः न स्वीकृतं स्यात्। तर्हि शोधशीर्षकं जागरूकतया करणीयं। पुनः वयं तु आज्ञागुरूणां ह्यविचारणीया इति शास्त्रेषु उच्यते किल। गुरोः यदेव गुरवः आदिशन्ति यत्किञ्चित् उपदिशन्ति तदेव निर्विचारैः कर्तव्यं। विचारो नाम तद्वचनेष्वनादनो महान् इति उच्यते किल। गुरुजी सर्वेपि गुरुजनाः एव, तत्रापि विशिष्य अस्माकं मार्गदर्शकाः ये भवन्ति ते अस्माकं कृते प्रतिपदं मार्गं दर्शयन्ति। हम किसी एक को
मार्गदर्शक रूप में चुनेंगे। तो उनकी अभिरुचि किस विषय में है, आपकी अभिरुचि किस विषय में है, उनका किस विषय में पकड़ है, आपका किस विषय में पकड़ है, या किस क्षेत्र में करना चाहते हैं। आप साहित्यिक है तो नाटक में करना चाहते हैं, या पद्य काव्य में करना चाहते हैं, या आप चंपू काव्य में करना चाहते हैं, या और कुछ अन्य विशेष में अलंकारों के बारे में ही आप फिर शब्दालंकार के बारे में करना चाहते हैं, या अर्थालंकार के बारे में करना चाहते हैं, या चित्र काव्य के बारे में करना चाहते हैं। आप क्या करना चाहते हैं और आपके गाइड क्या चाहते हैं आपसे, ये सब बहुत इंपॉर्टेंट है। इसीलिए गाइड से आपका संबंध जो है, आपका तालमेल जो है, वो बहुत इंपॉर्टेंट है। अतः भवतां भवतां मार्गदर्शकस्य च द्वयोः सामंजस्यं यावत् घनिष्ठं भवति तावत् भवतां कार्यं सरलं भवति। पुनश्च श्रमधन समयानां परिकल्पना प्रागेव उभयेषां स्यात्। समग्र भारते अद्यावधि विरचितानां व्याकरण ग्रंथानां अध्ययनमिति कश्चन स्वीकरोति चेत् केवलम् उत्तर भारतस्य केषाञ्चन राज्यानां अध्ययनेव सः श्रान्तः भवति, पुनः दक्षिण भारतम् आगन्तुमपि न शक्नोति। सा भवति तुगलक नीतिः इति उच्यते किल, तद्वद् भविष्यति। अतः श्रमः अधिकः श्रमः अपि न स्यात्, अधिकः धनव्ययः अपि न स्यात्, समयापेक्षे अपि न भवेत्। आवाज आ रही है ना? एवमेव आगच्छति। अस्तु, मध्ये मध्ये अहं संस्कृतेन हिन्द्याम् उभयमपि वदिष्यामि, क्लेशः नास्ति खलु? नास्ति। अस्तु, यदि शोधार्थिनः ये सन्ति अत्र, तेषां यदि क्लेशः भवति ते मध्ये अपि सूचयितुं शक्नुवन्ति, सन्देहः अस्ति चेत्। पुनः अधिकः उत्साहः अपि नापेक्षते। मम शीर्षकम् अथवा मम विषयः अत्यन्तं विशिष्टः विभिन्नः भवेत् इति सः चिन्तयति, अनन्तरं कार्यं तु तेनैव कर्तव्यं भवति। शोधकार्यं तु मार्गदर्शकः न करोति, शोधार्थी एव करोति, शोधाध्येता एव करोति इत्यतः अत्युत्साहः पापशङ्की इत्युक्तत्वात् अत्युत्साहः नापेक्षते, उत्साहः सुतराम् अपेक्षते। स्वानुसंधान क्षेत्र संबद्धानि पूर्वसूरिभिः संपादितानि शोधकार्याणि शोधप्रबन्धाः पंचशाः वा आमूलचूलम् अवलोकयितव्याः। अब मान लीजिए आप मीमांसा में या न्याय शास्त्र में शोध कार्य कर रहे हैं, तो आपसे पहले कामेश्वर सिंह दरभंगा विश्वविद्यालय हो या अन्य संस्कृत विश्वविद्यालय हो या सामान्य विश्वविद्यालय हो, वहां भी न्याय शास्त्र में बहुत सारे लोग अध्ययन किए हैं, अनुसंधान किए हैं। तो उन लोगों का अनुसंधान का क्या है, उन लोग क्या क्या किए हैं, उसको एक या दो अनुसंधान आप देख लेंगे तो आपको एक विचार आइडिया आ जाएगा आपको क्या करना है। आपको न्याय शास्त्र में किस प्रकार का विषय लेना है, इसका एक परिकल्पना आपको आ जाएगी। इसलिए हमारे जो पूर्वज है, सीनियर्स जो है, वो लोग क्या क्या किए हैं न्याय शास्त्र में, किस किस विषय में किए हैं, किस किस अनुमान खंड में किए हैं या किस में किए हैं, उस विषय में देखना पड़ेगा आपको। सूत्र के ऊपर कितने लोग किए हैं, भाष्य के ऊपर कितने लोग किए हैं, टीकाओं के ऊपर कितने किए हैं, ये सब हमें देखना पड़ेगा। इस विषय को देख के ही हमें काम करना पड़ेगा। हरिओम। अग्रे प्रायः भवन्तः ये शोधाध्येतारः सन्ति, तेषां करकमलेषु एतावत् पर्यन्तं पूर्वसूरिणाम् अनुसन्धानानि नैव विलसन्ति। भवन्तः एतस्य कार्यस्य अनन्तरं वा छात्रः अथवा ऑनलाइन मध्ये अपि क्वचित् उपलभ्यते, परन्तु हिन्द्यामेव उपलभ्यते। संस्कृतस्य अनुसन्धानानि अन्तर्जालपुटेषु न तथा दृश्यन्ते अद्यापि, तद्विषये मया वक्तव्यं वर्तते। प्राक् शोधप्रबन्धेषु इतः पूर्वं रिसर्च तत् थीसिस यद् भवति, जो हमारे पूर्वज जो लोग हैं या तो सीनियर जो लोग हैं, वो लोग जो पीएचडी किए हैं, उनका जो थीसिस है वो सब आपको देखना पड़ेगा। उसमें एक लास्ट में अंत में एक चैप्टर होता है या कुछ पन्ने होते हैं, उसमें लिखा होता है भावी अनुसंधातॄणां कृते संसूचनाः। आगे जो अनुसंधान करने वाले हैं उन लोगों के लिए संसूचनाएं वहां पर लिपिबद्ध होते हैं, उनको देखना पड़ेगा। तब आपको पता चलेगा किस किस विषय पर अध्ययन अब तक हुआ है, किस किस विषय पर अब तक अध्ययन नहीं हुआ है। चाहे आप न्याय शास्त्र में कीजिए, व्याकरण में कीजिए,
शिक्षा शास्त्र में कीजिए, कुछ भी कीजिए आप, भावी अनुसंधात्र मतलब आप लोग, आगे जो अनुसंधान करने वाले हैं आप ही लोग हैं, तो आप लोगों के लिए यहाँ पर देखना होगा, अवश्य देखना होगा। नामूलं लिख्यते किंचित न अनपेक्षितमुच्यते इति इदं सूत्रं मनसि संकलय्य एव शोध समस्या संपादयितव्या। तत्र कवेः कल्पना भवितुमर्हति, शोधाध्येतुः तादृशी कल्पना न भवेत् शोधशीर्षकस्य चयनावसरे। असंबद्धं वा प्रमाणरहितं वा शीर्षकं कदापि न स्वीकर्तव्यम्, तत्तु अनर्थाय कल्पते। किंच अनपेक्षितमपि न स्यात्। शॉर्ट एंड स्वीट इति उच्यते किल, अस्माकं शीर्षकं कीदृशं भवेत् इत्युक्ते सारगर्भितं, संक्षिप्तं, चित्ताकर्षकं च भवेत्, अत्यन्तं सरलं भवेत्, अत्यन्तम् आकर्षकमपि भवेत्। तर्हि तत्र अनपेक्षिताः विचाराः, अध्येतुम् अशक्याः विचाराः, विश्लेषयितुम् अशक्याः विचाराः तत्र न भवेयुः। विविध शोधग्रन्थानाम् आरम्भेषु अन्तिमेषु च पुटेषु संशोधकैः लेखकैः उल्लिखिताः अनुभववेद्याः विचाराः, तैः सम्मुखीकृताः समस्याश्च सश्रद्धं जीर्णीकर्तव्याः। व्याकरण शास्त्र के इतिहास के बारे में बहुत सारे लोग ग्रंथ लिखे हैं, न्याय शास्त्र के इतिहास के बारे में लिखे हैं, अलंकार शास्त्र के इतिहास के बारे में लिखे हैं बहुत सारे लोग, राधा वल्लभ त्रिपाठी जी जैसे बहुत सारे लोग इतिहास के बारे में, बहुत सारे साहित्य शास्त्र के इतिहास के बारे में, इसी तरह मीमांसा शास्त्र के इतिहास के बारे में। तो उसको पढ़िए, उसके मतलब पीठिका भाग में वो लिखते हैं क्या क्या समस्या हमें सामना करने पड़ा उस समय, समस्या सामने करने पड़ी, समस्याएं सामने करने पड़ी, ये तो हमें देखना पड़ेगा उस समय। तो हम लोग क्या करते हैं, किसी एक किताब को उठा लेते हैं, तो उसके जैसे मेरे पास है अभी एक किताब है, मैं आपको एक बता रहा हूँ, भारतीय दर्शन, डॉक्टर BN सिंह, डॉक्टर आशा सिंह, पुरानी किताब है, वाराणसी से पब्लिश्ड है। इसका जो पेज होता है, शुरुआत जो होता है, उसको हम नहीं पढ़ते, हम सीधा चले जाते हैं। लेखक जो है वो क्या लिखा है, प्राकथन क्या है, उसमें प्राकथन में भारतीय दर्शन के ऊपर वस्तुनिष्ठ किताब लिखते समय मुझे क्या क्या समस्या हुई वो सब लिखे हैं, उसके बारे में जिसका प्रकाशक जो है वो भी बहुत कुछ लिखे हैं। ये सब हम नहीं पढ़ते हैं, मगर जब हम रिसर्च स्कॉलर बन जाते हैं, शोधाध्येता या शोधार्थी बन जाते हैं, तब हमें ये सब पढ़ना होगा। और लास्ट पेज में भी हमें देखना पड़ेगा कि उसमें भी क्या क्या दिए हैं। और हर एक शास्त्र का इतिहास का ग्रंथ जो भी हम देख लेंगे तो हमें बहुत कुछ विचार या आइडिया मिल जाएगा कि हमें यहाँ तक अध्ययन नहीं हुआ है, इस विषय को हमें लेना है। अनुकरण प्रवृत्ति ही तुच्छा त्याज्या च, ये तो आप जरूर जानिए। ये तो मैंने देखा, खास करके हमारे जो शिक्षा शास्त्र है, शिक्षा विभाग में अलग अलग, चाहे वो संस्कृत में हो अन्य जगह में हो, क्या करता है, किसी एक ने मध्य प्रदेश राज्ये अध्ययनरतानां छात्राणां सामयिक स्थितिगतीनां अध्ययनम इति करोति चेत एषा तत्कट करोति। मध्य प्रदेश हो गए ना, तो बाद में एषा लिखति उत्तर प्रदेशे अध्ययनरतानां छात्राणां सामयिक स्थितिगतीनां अध्ययनम। तो अनन्तरं कर्नाटक राज्ये अधीयानानां छात्राणां सामयिक स्थितिगतेः अध्ययनम, अनन्तरं केरल राज्यस्य, एवं कर्तयित्वा तदेव पिष्टपेषणं भविष्यति। ऐसा नहीं करना चाहिए, याद रखिए, ये नकल करना कहते हैं, कभी भी ये नहीं कर सकते आप। इससे आपका जो PhD थीसिस है उसका महत्व अपने आप कम हो जाएगा, इसलिए ऐसा नकल नहीं कर सकते आप, बिल्कुल आपका दलशः विश्लेषयितुं योग्यमेव शीर्षकं शोध प्रबंधार्थम आरचनीयं च। हम सब शास्त्र पढ़ के आए हैं, कोई एक लक्षण या सूत्र है तो उसका दलशः हम विश्लेषण करते हैं, वैसे ही हमारा जो शोध शीर्षक जो है उसका भी हम दलशः विश्लेषण करने के लिए योग्य की रचना हमें करनी है, या इस प्रकार का संरचना हमें करनी चाहिए, आरचना हमें करनी चाहिए। अनुसंधान शीर्षकम संक्षिप्तम जिज्ञासोद्बोधकं च स्यात्। तर्हि इदम् अवश्यं स्मरन्तु, भूलोके न केवलं वयम् अनुसंधान कार्यं कुर्मः,
बहवः कुर्वन्ति, लक्षशः अनुसन्धानकार्यं कुर्वन्ति, संस्कृतेऽपि सहस्राधिकाः एतावत्पर्यन्तम् अनुसन्धानकार्याणि सम्पादितवन्तः। तर्हि तत्सर्वं किमर्थम् इत्युक्ते बालानां सुखबोधाय भवति। सामान्यतः अनुसन्धानं मनीषिणां तोषाय, बालानां सुखबोधाय भवति सामान्यतः। तर्हि अस्माभिः तत् चिन्तनीयं भवति यत् अस्माकं यत् शोधशीर्षकं वर्तते तत् संक्षिप्तमपि भवेत्, जिज्ञासायाः उद्बोधकमपि, ज्ञातुम् इच्छा भवेत्, अरे इसमें क्या होगा, किस प्रकार का अनुसंधान इन्होंने किया है। प्रायः स्मरन्ति, अस्माकं यदुवीर महोदयाः अपि स्मरन्ति, भूषणसारस्य समीक्षात्मकम् अध्ययनम् इति तत्र तिरुपति विद्यापीठीयैः आचार्यैः कुलपतिचरैः रामकृष्णमाचार्युलु वर्यैः स्वीयः शोधप्रबन्धः मण्डितः। स च शोधप्रबन्धः एवमेव खलु महोदय? एवमेव अत्यन्तं। स च शोधप्रबन्धः मया पुस्तकाकारेण यदा बहिरागतः सः पठितः। नाहं वैयाकरणः, परन्तु तेषां शोधप्रबन्धः अवैयाकरणाः अपि लीलया पठित्वा भूषणसारसदृशस्य ग्रन्थस्य समीक्षात्मकम् अध्ययनं तथा सुलभं नास्ति। शाब्दबोधमधिकृत्य तु भ्रान्तिः भवति, नितरां भ्रान्तिः भवति। तत्र यदुवीर स्वरूपवर्याः शाब्दबोधादिषु अत्यन्तं निपुणाः दक्षाः सन्ति, परन्तु सामान्यः जनोपि यस्य शास्त्रान्तरे गतिरस्ति सः अपि अवगन्तुं प्रभवति, तथा तैः शोधकार्यं सम्पादितम्। अहं केवलम् अन्यद् एकम् उदाहरणरूपेण उक्तवान्। तर्हि जिज्ञासायाः उद्बोधकं स्यात् अस्माकं शोधकार्यं, तदानीमेव तत् परिगण्यते, नो चेत् अस्माकमपि तत्र शतेषु एकम् इति भवति। महोदय गतं वा एतत् पीपीटी? न दृश्यते वा? न, इदानीं न दृश्यते। दृश्यते इदानीं। शोध शीर्षक चयनावसरे ये पार्टिसिपेंट्स जो है वो सुन रहे हैं ना? हाँ, उनको म्यूट किया हुआ है, वो सब सुन रहे हैं। 72 लोग जुड़े हैं। शोध शीर्षक आप म्यूट करेंगे तो कोई समस्या नहीं है, वो भी म्यूट करके सुनने लगेंगे तो दिक्कत। नहीं, वो सब आपको शोध शीर्षक चयनावसरे समग्र संस्कृत वाङ्मय इतिहासः विविध विश्वविद्यालयानां कृत शोध कार्यसूच्यः लिस्ट आपको मिल जाती है। तो आपके सबके पास तो इंटरनेट है ही है, आप ढूंढ सकते हैं, मगर एलबीएस का जहां तक मैं जानता हूं, तिरुपति और एलबीएस का कुछ अब तक अपलोड किए हैं, बाकी तो अब तक उपलब्ध नहीं है कैटलॉग। आप ऐसे भी कर सकते हैं, ओरिएंटल रिसर्च इंस्टीट्यूशंस है, मैसूर में है, तिरुपति में है, काशी में है, वहां जाके भी आप कलेक्ट कर सकते हैं। अब तक अपने अपने शास्त्र में कितने किताबें मुद्रित रूप में या पांडुलिपि के रूप में उपलब्ध है, वहां पर आपको सूची मिलेगी, उसको देख के भी आपको विषय चयन करना चाहिए। सिलेक्शन ऑफ द प्रॉब्लम या रिसर्च, सिलेक्शन ऑफ रिसर्च टॉपिक, कुछ भी कहिए। निर्दिष्ट शास्त्रीय शोध पत्रिकाः च सुष्ठु अध्येतव्याः। इदानीं न्यायशास्त्रे अन्वीक्षा इति या पत्रिका आगच्छति, एवमेव व्याकरणशास्त्रे शाब्दी इति अस्ति इति चिन्तयामि, एवमेव शिक्षाधारा वा भवतु, शिक्षाकुसुमाञ्जलिः इति शिक्षाशास्त्रे वा भवतु, स्वस्य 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 शास्त्रस्य काचित् विशिष्टा पत्रिका भवति किल, तां पत्रिकाम् एकवारं भवन्तः परिशीलयन्तु, स्वशास्त्रीयां पत्रिकां परिशीलयन्तु। नो चेत् संस्थानस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य संस्कृत विमर्शः आबहो कालात् प्रकाश्यते, तामपि एकवारं भवन्तः परिशीलयितुं शक्नुवन्ति। षाण्मासिकी पत्रिका भवति, मासिकी पत्रिका अपि वर्तते। स्वशास्त्रस्य मासिकी पत्रिका प्रायः अल्पा एव, षाण्मासिकी पत्रिका तो अस्ति एव। ताः पत्रिकाः भवद्भिः द्रष्टव्याः। अपने अपने शास्त्र के जितने भी पत्र पत्रिकाएं हैं उनको देखने से भी आपको कुछ आइडिया मिलेगा, हाँ मुझे यहाँ से और ओरिएंटल इंस्टीट्यूशन में जाना है और इंटरनेट में सर्च करना है, उसी एक टाइटल ले लीजिए, उस टाइटल को आप टाइप कीजिए, फिर आप बाद में नीचे देख लीजिए कहाँ पर वो सर्च हो रहा है। इतना गूगल सर्च वो खुद करके दे देता है आपका। यदि गूगल को, आपका गूगल सर्च इंजन को आप पता करवाएंगे वो पता करेगा। तो ये भी आपको, आपके लिए शायद कंप्यूटर के बारे में एक क्लास लेंगे कोई, उसमें उस समय गूगल सर्च इंजन को, सर्च इंजन से आपका मुलाकात कैसे हो, कैसे आपको पॉपुलैरिटी मिलना चाहिए अपने शोध से, वो सब आपको पढ़ाएंगे।
उसमें मैं नहीं पढ़ा सकता, मैं भी अभी भी सीख रहा हूँ। विनायकं प्रकुर्वाणो रचयामास वानरम् इत्येतादृशी स्थितिः मा भूदित्यतः प्रतिपदं मार्गदर्शकस्य साहाय्यं स्वीकृत्य एव कार्यं सम्पादनीयम्। तर्हि गणपतेः मूर्तिं निर्मातुं गतवान्, परन्तु वानरस्य निर्माणं कृतवान् इति यथा न भवेत् तथा अस्माभिः यत्नः कर्तव्यः। इदानीम् अग्रिमः विषयः भवति शोधाध्ययन विभाजन प्रविधिः। भवन्तः जानन्ति पञ्चावयवं न्यायः इति, प्रतिज्ञा हेतु उदाहरणोपनेन निगमनं चेति पञ्चावयवं न्यायः इति, 5 steps in research इति उच्यते। न्यायशास्त्रे इत्येव न, सामान्यतः कति अध्यायाः भवेयुः इत्युक्ते 5 इति वदामः। पञ्चस्वेव पञ्चत्वं गच्छति सा। 5 अध्यायाः व्यवस्थितरूपेण लेखितुमेव सुमहान् कालः अपेक्षते। एषः दीर्घीकरोति चेत् किमपि प्रयोजनं नास्ति। केचन षडध्यायाः भवन्तु, 7, 8, 9, 10, अधिकस्य अधिकं फलम् अत्र तु न लभ्यते। मया पूर्वमेव उक्तं 200 पुटानि भवन्ति चेदपि भवताम् अनुमन्यते। इतोपि न्यूनानि सन्ति, परन्तु इदानीं वैकल्पिकाः विचाराः अत्र न वक्तव्याः। एतदनु 5 अध्यायाः यथाशक्ति शोध प्रबंधे भवेयुः। इस विषय में आप आगे भी मेरे साथ चर्चा कर सकते हैं। शोधस्य सोपानानि 5 इति आधुनिकानामपि राद्धान्तः, 5 steps in research। अतः दीर्घीकरण व्यापारः नैव भवेत्। स्वयं दीर्घतरो व्यापारः इति उच्यते किल अभिधायाः विषये, तद्वद् न भवेत्। एक रिसर्च थीसिस में, एक शोध प्रबंध में 5 अध्याय है तो ठीक है, उससे ज्यादा हाँ फिर एक सारांश का अलग ही करेंगे ऐसा कहेंगे तो और भी एक जोड़ सकते हैं, मगर 5 में ही हो जाएगा। 5सु एव अध्यायेषु वयम् अस्माकं कार्यं सम्पादयितुं शक्नुमः। इदानीं ताडपत्राणि आश्रित्य यदि कश्चन अध्ययनं करोति तर्हि सः 15 अध्यायाः सन्ति चेदपि सः अध्यायमपि खण्डशः विभज्य एकैकस्मिन् अध्याये निक्षिप्यापि कर्तुं शक्नोति, अथवा यथा अस्ति तथा सः मुद्रयितुमपि शक्नोति। तदीयम् अनन्तरं मार्गदर्शकाणां मार्गदर्शनं यथा भवति सः तथा कर्तुं प्रभवति। भूमिका, विषयोपस्थापनं, शोध प्रकृतिः, नेचर ऑफ रिसर्च, एनालिसिस विश्लेषणं, सिंथेसिस संश्लेषणम् इति 5सु अध्यायेष्वेव कार्यं सम्पादयितुं शक्यते। भूमिका इंट्रोडक्शन भवति, कस्मिन् शास्त्रे कस्मिन् विषये भवद्भिः अध्ययनं कृतम् एतत् सर्वमपि तत्र भवति। अनन्तरं यः विशिष्टः विषयः शोधार्थं स्वीकृतः सः विषयः द्वितीये अध्याये भवति, तद्विषये एतावत् पर्यन्तं कैः अध्ययनं कृतं तत्सर्वं भविष्यति। तृतीये अध्याये शोध प्रकृतिम् आश्रित्य भवान् कथम् अध्ययनं करोति, कथं सामग्र्यः अथवा भवतः अनुसन्धानार्थम् अपेक्षितानि उपकरणानि, वस्तूनि, पदार्थाः, ग्रन्थाः कथं भवान् एकत्रीकरोति, कः विधिः भवता स्वीक्रियते, सर्वेक्षणः विधिः वा, वर्णनात्मक विधिः वा, व्याख्यात्मक विधिः वा, प्रयोगात्मक विधिः वा, ऐतिहासिक विधिः वा, कः विधिः भवता स्वीक्रियते तत्सर्वम् अत्र वक्ष्यति। अग्रे भवति विश्लेषणम् इति 4th भवति। सामान्यतः 4th अत्यन्तं प्रधानः भवति। यदि 5 अध्यायाः सन्ति चेत् तर्हि प्रधानः हृदयभागः भवति 4th अध्यायः। संश्लेषणात्मकं तस्यैव साररूपं भवति अन्तिमः अध्यायः। सम्पूर्णं किमपि कृतं सारांशरूपेण अत्र 5मे अध्याये लिख्यते। एवं 5सु अध्यायेषु अस्माभिः कार्यं कर्तुं शक्यते। पीठिकाध्यायः नैव दीर्घीकर्तव्यः। कदाचित् किं भवति, शोधशीर्षकं चितमस्ति परन्तु तत्र विषयाः अधिकाः न सन्ति इति केचन प्रथमाध्याये एव 150 पेज् लिखन्ति अथवा 80 to 85 पेज् तत्रैव लिखन्ति। अनन्तरं 4थे अध्याये केवलं 20-30 पेज् भवन्ति। एवं न भवेत्, यतः ये परीक्षकाः भवन्ति अत्यन्तं कुशलाः भवन्ति। अस्माकं शास्त्रज्ञाः, शास्त्रपण्डिताः ते पश्यन्ति, यदा शोधप्रबन्धस्य गात्रं पश्यन्ति तदानीमेव ज्ञातुं प्रभवन्ति ते अस्मिन् शोधे किं किम् अस्ति ग्रहीतुं योग्यमिति। अतः पीठिकाध्यायः फर्स्ट चैप्टर यद्भवति तत्र व्याकरणस्य गुणगानं वा, साहित्यस्य गुणगानं वा, दर्शनस्य गुणगानं वा, शिक्षाशास्त्रस्य महिमा वर्णन परंपरा वा तत्र बलात् न पूरणीयं भवति।
एवञ्च पीठिकाध्यायः अग्रे न अधिकः न भवेत्। एवमेव स्वशास्त्राणां गुणगानं न कर्तव्यं, यद्वा तद्वा अपि न लेखनीयं। यथास्मै रोचते विश्वं तथेदं परिवर्तते इति तु कवेः भवति, न तु शोधाद्येति। एवं 5सु अध्यायेषु विभक्ते शोधप्रबन्धे आत्मस्थानीयः अध्यायः नाम 4थोऽध्यायः। अतः सर्वाधिकं ध्यानं तदध्यायस्य संरचनायां स्यात्। 4th चैप्टर जो है उसके ऊपर आपको अधिक ध्यान देना होगा, नजर तो उसी पर पड़ती है। 4th चैप्टर के ऊपर ही सर्वाधिक लोग ध्यान देते हैं कि क्या लिखे। पहले पन्ने पर देखते हैं या ऐसे ही कुछ लिखे हैं या इसमें कुछ सार तत्व है या नहीं, वो देखते हैं। अनंतरम भवति प्रत्येकमपि अध्यायस्य प्रत्येकमपि पुटे फुट्नोट इति यदुच्यते, पादटिप्पणी इति उच्यते, भवेदिति नास्ति। पादटिप्पण्यः भवेयुः इति नास्ति नियमः, परन्तु तासाम् अभावे अध्यायाः नीरसाः भवन्ति। सप्रमाणं सोदाहरणं सदृष्टान्तं वक्तव्यमिति उच्यते किल अस्माभिः। यत्किमपि वक्तव्यं चेत् तत्पूर्वमेव उक्तं किल, मल्लिनाथस्य वचनं नामूलं लिख्यते किञ्चित्, अमूलं किमपि न लिख्यते इति, अप्रमाणं किमपि न लिख्यते इति। साक्ष्यम्, एविडेन्स्, विदौट् एविडेन्स् किमपि अहं न लेखिष्यामि इति मल्लिनाथेन उक्तं। तद्वदेव विदौट् एविडेन्स् सुभाषितस्य वा सूत्रस्य वा उल्लेखः पादटिप्पण्यां तत्र अवश्यं कर्तव्यः भवति। तदेव अस्माकं कार्यमपि भवति। तर्हि पादटिप्पण्यः भवन्ति चेत् सुन्दरं भवति, भवतां शोधप्रबन्धः सर्वाङ्गपूर्णः भविष्यति। अतः तदपि प्रत्येकस्मिन्नपि अध्याये भवन्तः योजयन्तु, यथाशक्ति योजयन्तु। सप्रमाणं सश्लोकं, श्लोकाः सन्ति श्लोकान् योजयन्तु, सुभाषितानि सन्ति सुभाषितानि योजयन्तु। कस्मात् ग्रन्थात् कस्मात् पुटात् भवद्भिः उल्लेखः कस्यां भाषायां वर्तते तस्यापि उल्लेखं कुर्वन्तु। तस्यापि परिशीलनं क्वचित् कुर्वन्ति परीक्षकाः। अतः तत्र यद्वा तद्वा अपि न लिखन्तु, कदापि तथा न करणीयम् अस्माभिः। न कुर्वन्ति परन्तु तद् वक्तव्यं। केचन तादृशाः अपि भवन्ति किमपि न पश्यन्ति। तर्हि किं पश्यन्ति इत्युक्ते एकः शोधप्रबन्धः दत्तः चेत् तत्र साक्षात् गत्वा परिशीलित ग्रन्थसूची इति भवति। परिशीलित ग्रन्थसूच्याम् अस्माभिः किं क्रियते, बहवः ग्रन्थाः अस्माभिः पठिताः इति कृत्वा अकारादिक्रमेण यथा सुभाषित रत्नभाण्डागारे दृश्यते तद्वद् वयं ग्रन्थान् तत्र लिखामः। एतत् अहं यदपि वदामि एतत् केवलम् एतद् नास्ति, वास्तविकमेव। एकः अध्यापकः, एकः महान्तः राष्ट्रपति पुरस्कृतः विद्वान् अभवत् गतवर्षे भाषणावसरे, एवम् आत्मीय भाषणावसरे। अहं कदापि एवं न चिन्तितः। तैः सम्पूर्णशोधप्रबन्धस्य अन्ते परिशीलित ग्रन्थसूच्यां विद्यमानः एकः सः गत्वा आङ्ग्लभाषायाः एकं ग्रन्थं तत्र लिखितवान्। संस्कृतस्य हिन्द्यां वा कथञ्चित् चलति, परन्तु सः ग्रन्थस्य एषः आङ्ग्लभाषायाम् एकं पदमपि वक्तुं न शक्नोति, वृथा योजितवान्। तर्हि ते सम्यक् ग्रहीतवन्तः। परन्तु एवं न भवेत्। एतत्तु मया उच्यते परिशीलित ग्रन्थसूच्यां यतः पुटपूर्णबुद्ध्या एतादृशं कार्यम् अस्माभिः पेज् भर्न तथा भूतानामेव ख्याति। तदपि सत्यमेव। किं कर्तुं तत् कालमहिमा, कलिविडम्बना इति उच्यते किल, तद् क्वचित् भवति, किमपि कर्तुं न शक्यते। अनन्तरम् एतत् बहु इम्पार्टेण्ट् भवति। शोधाध्येतारः तीर्थकाकायन्ते चेत् तर्हि कालान्तरे कष्टं भविष्यति। एतद् तीर्थकाकः इति शब्दस्य व्याख्यानं ते अस्माकं शास्त्रिवर्याः कर्तुं प्रभवन्ति। तीर्थध्वांसः, तीर्थकाकः, एवम् एतादृश शब्दाः तत्र नाम एकत्र स्थिरं न तिष्ठति। सः वदति एतेषाम् अधीने मार्गदर्शने एतद्विषये अनुसन्धानं करोमि, श्वः आगत्य वदति एतद् मास्तु, काव्ये मास्तु, अहं नाटकेषु स्वीकरोमि। परश्वः आगत्य वदति काव्येपि मास्तु भोः, नाटकेपि मास्तु, अहं तत्र पुराणं स्वीकृत्य करोमि। अरे पुराणमपि मास्तु भोः, तत्र किमपि नूतनं मनोवैज्ञानिकं तत्त्वम् अधिकृत्य काव्येषु अध्ययनं करोमि इति वदति। एवम् एते, अथवा एतस्य मार्गदर्शकस्य अधीने भवतु, एते मास्तु, श्वः एवं न भवेत्।
स्थिरता अपेक्षिते अस्माकं विषयचयनाय वा भवतु अध्यायविभजने वा भवतु अनुसंधान मार्गदर्शकाः ये भवन्ति तेषां चयने वा भवतु अस्माकं स्थिरता अपेक्षिते तीर्थकाकाः भविष्यामः चेत् अस्माकं स्थितिः अत्यन्तम् अनन्तरं पश्यतो हराः अपि नैव वर्तेरम् पश्यतो हराः इति स्वर्णकारः यः भवति तदर्थम् उपयुज्यते देख देख दे चोरी करते हैं ना देखते देखते चोरी करना पश्यतो हरः इति शब्दस्य हिन्द्याम् अनुवादः कथमिति अहं न जानामि देखते देखते चोरी किया इति वद्भवति अन्येषां प्रबन्धात् शोधप्रबन्धात् भवन्तः तथा यदि एतत् कुर्वन्ति तर्हि अग्रे कष्टं भवति एतादृशं कार्यम् अस्माभिः न कर्तव्यम् अथवा केचन किं कुर्वन्ति तेनापि न्यायशास्त्रे अध्ययनं कृतं मयापि न्यायशास्त्रे अध्ययनं कृतं तेनापि अनुमानम् आश्रित्य अध्ययनं कृतं मयापि अनुमानम् आश्रित्य कृतं तेनापि गौतमीयं सूत्रं स्वीकृतं मयापि गौतमीयं स्वीकृतं तर्हि भवतु तस्य अध्यायस्य केचन कानिचन पुटानि ममापि भवन्तु केवलं प्रथमां पङ्क्तिं परित्यज्य अथवा परिवर्त्य अहं स्थापयामि इति वदति चेत् अग्रे क्लेशः भवति तत्रापि अद्यत्वे किं भविष्यति इति अहं तत्र अग्रे वक्ष्यामि भवन्तः शृण्वन्तु इदानीं कर्णाटके तत्र एतद् उच्यते अत्रैव लास्ट् पायिण्ट् मध्ये एव अस्ति कापि पेस्ट् यद् भवति भवन्तः तद् सुतरां न कर्तव्यं किमर्थम् इत्युक्ते तदच्यते किल गङ्गासैकतलिङ्गेन नष्टं मे ताम्रभाजनम् इति गतानुगतिको लोकः न लोकोपानमार्तिकः इति तत् किं कुर्वन्ति भवन्तां साफ्ट् कापी ते पृच्छन्ति अग्रिमं स्लैड् प्रति गच्छन्तु महोदय नेक्स्ट् स्लैड् एतद्विषये भवन्तः सर्वदा स्मरन्तु साफ्ट् कापी भवति किल भवतां शोधप्रबन्धस्य साफ्ट् कापी यद् भवति तत् स्वीकुर्वन्ति के स्वीकुर्वन्ति विश्वविद्यालयाः ये शोधविभागः भवति सः शोधविभागः स्वीकरोति अवश्यं स्वीकरोति हार्ड कॉपी रूपेण 6 शोधप्रबन्धान् स्वीकुर्वन्ति सामान्यतः 6 अद्यत्वे 7 उच्यते अत्र 7 प्रतिकृतयः हार्ड कॉपीस् 7 हार्ड कॉपीस् ऑफ पर्टिकुलर थीसिस स्वीक्रियते तर्हि तदतिरिच्य सॉफ्ट कॉपी अपि सीडी रूपेण वा पेन ड्राइव मध्ये वा दातव्यमेव भवति तर्हि तद् किमर्थं भवति इत्युक्ते तत्रत्यं पुटमेकं रैंडम सैम्पलिंग माध्यमेन ते स्वीकृत्य नेट मध्ये निक्षिपन्ति तत् कुत्रापि लभ्यते वा इति अथवा स्व अनुसन्धानस्य जालपुटं गत्वा तत्र परिशीलयन्ति तर्हि एतत् कष्टं भवति यदि वयं नकल कुर्मः कॉपी पेस्ट कुर्मः तर्हि गृहीताः भवेम तत्तु महापराधः भवति कृतिचौर्यम् इति उच्यते किल अनुसन्धानस्य चौर्यं क्रियते चेत् कदापि जीवने पुनः डॉक्टरेट इति उपाधिः न लभ्यते अतः नकल नहीं कर सकते आप बिल्कुल मत कीजिए नहीं करने वाले हैं फिर भी हमें बोलना पड़ता है तर्हि पुनः अस्माकं किंचन अनुसंधानं भवति किल तद् किंचित् भिन्नं विशिष्टं भवेत् तेन अस्माकं ख्यातिः अपि लभ्यते विख्यातिः भवेत् न तु कुख्यातिः तर्हि तादृशं कार्यम् अस्माभिः करणीयं भवति अत्र दशमः यः बिन्दुः अस्ति एतद्विषये प्रायः दिनमेकमपि अपर्याप्तं भवति वक्तुं रिसर्च प्रपोजल फाइनल सिनॉप्सिस अथवा सिनॉप्सिस अनन्तरं रिसर्च थीसिस एतेषु एकरूपता भवेत् रिसर्च प्रपोजल नाम शोध प्रबन्धस्य लेखनात् प्राक् शोध समित्याः पुरतः यः प्रस्तावः प्रस्तुतीक्रियते रिसर्च प्रपोजल इति उच्यते तत्र अन्ते शोधसारः शोध प्रबन्धोत्तरं शोध प्रबन्धस्य समर्पणात् किञ्चित् पूर्वं यत् अहं शोध प्रबन्धं समर्पयितु कामः समर्पयन् अस्मि इति वदन् शोधसारं ददाति एवञ्च शोधप्रबन्धे शोधसारे शोधप्रस्तावे च एकरूपता भवेत् तत्र भिन्नता न भवेत् तत्र अध्यायक्रमेषु वा भवेत् विषयविभाजने वा भवेत् तत्र कदापि भेदः अस्माकं न भवेत् एकैकोऽपि एकैकः द्वीपायते चेत् तर्हि अरण्यरोदनायते शोधाद्यतुर्दशा द्वीपवद् न भवेत् तत्र समानता भवेत् नाम शोधप्रस्तावे शोधसारे शोधप्रबन्धे चेत् भूमिका लेखन प्रविधिः अयमपि अत्यन्तं विशिष्टः भवति आमुखम् आननम् इति उच्यते किल प्राग्भागः प्रस्तावनात्मकः भागः पीठिकाभागः यद्वा वदतु भूमिकाभागः इति उच्यते पीठिकाध्यायः इत्यपि उच्यते अस्य लेखनावसरे अवधेयाः अंशाः केचन वर्तन्ते भूमिकायाः प्रारूपं प्रागेव चिन्तनीयम् तत्र लेखनात् पूर्वमेव वयं तु तत्र
व्यासवद् महाभारतं लेखितुं न गच्छामः वयम्। अस्माकं कार्यं व्यासविरचिता गणेशरचिता इति अस्ति किल, तद्वद् न भवेत्। तत्र भूमिकायाः प्रारूपं तेषां तु आसीदेव, अस्माकमपि मनसि प्रारूपं प्रागेव स्यात्। तत्र एवम् उच्यते किल, व्यासेन उक्तं यावत्पर्यन्तम् अनुस्यूततया उच्यते तावत्पर्यन्तम् अहं लेखिष्यामि इति। गणेशव्यासयोर्मध्ये संवादः संवृत्तः, तर्हि लेखना यावान् समयः लेखितुं स्वीक्रियते स्म तस्मिन्नेव समये व्यासेन चिन्तनमपि क्रियते स्म इति उच्यते। तद् एवम् अस्माकं प्रारूपं भवेत्। मया भूमिकायां पीठिकायां के अंशाः योजनीयाः, के विचाराः लेखनीयाः इति। महाजनो येन गतस्स पन्थाः इति भावः क्वचित् स्यादेव। अस्माकं पूर्वसूरिणः अथवा पूर्वं ये अस्माकं शास्त्रे अनुसन्धानकार्यं कृतवन्तः ते कथम् अनुसन्धानं कृतवन्तः, तैः पीठिकाध्याये कथं लिखितम्, एतत् सर्वमपि ज्ञातव्यं भवति। क्वचित् तेषामपि सम्पर्कः यथाशक्ति कर्तव्यः। तैः दूरवाण्या वा, अद्यत्वे दूरवाणी अस्ति एव, पर्वतीय प्रदेशीयाः वा भवन्तु, वयं सम्पर्कं कर्तुं शक्नुमः। काः समस्याः सूचनाः तत्र प्रदत्ताः वैवा मध्ये, एतत् सर्वमपि अस्माभिः ज्ञातव्यम्। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तमजनाः न परित्यजन्ति इति श्लोकवाक्यं सर्वदा शोधार्थिभिः स्मर्तव्यमेव भवति। एतत् किमर्थम् उच्यते इत्युक्ते, मेनुस्क्रिप्ट् इति यदुच्यते, ताडपत्रं स्वीकृत्य भवन्तः अध्ययनकार्यं कुर्वन्ति इत्युक्ते ताडपत्राणि तथा न यच्छन्ति। क्वचित् हार्ड कॉपी रूपेण तत् ताडपत्रम् अत्यन्तं सूक्ष्मं भवति, नष्टं भवति। कदाचित् किमुच्यते, केवलं कर्गजेष्वेव इति न, पर्णेषु लिखितं स्यात्, वस्त्रेषु अपि लिखितं स्यात्, तर्हि तत् सर्वं दातुं ते सिद्धाः न भवन्ति। फोटो जेराक्स् कर्तुम् अपि, फोटोकॉपी कर्तुमपि ते क्वचित् न यच्छन्ति, फोटो स्वीकर्तुमपि न यच्छन्ति। अद्य मास्तु श्वः आगच्छतु, एवं बहुविधपीडा भवति, भवन्तः सम्मुखीकुर्वन्ति क्वचित्। यतः ताडपत्रम् अथवा मैनुस्क्रिप्ट् स्वीकृत्य भवन्तः अध्ययनं कुर्वन्ति, न्यूनातिन्यूनं तिस्रः मात्रकाः उपलभ्येरन् तदानीमेव कर्तुं शक्यते इति कश्चन सामान्यः नियमः वर्तते। मैनुस्क्रिप्ट् विषये प्रायः भवद्भिः तत्र व्याख्यानानि आयोजितानि स्युः, नो चेत् तद्विषयेपि ते वक्ष्यन्ति। अनन्तरं ग्रन्थस्य भूमिका भिन्ना, कथायाः भूमिका भिन्ना, आत्मवृत्तान्तस्य भूमिका च यथा भिन्ना भिन्ना च भवति, तद्वदेव शोधप्रबन्धस्यापि भूमिका, इंट्रोडक्शन अथवा पीठिका भिन्ना एव भवति। ग्रन्थस्य भूमिकायां यथा लिखति तद्वदेव कथायां न लिखति। आत्मवृत्तान्ते यथा लिखति तथापि न भवति, अत्यधिकं वस्तुनिष्ठं भवति। कथा शोधप्रबन्धः व्यक्तिनिष्ठः भवति, तन्नाम व्यक्तिविशेषः लिखति, परन्तु तत्रत्यः विचारः यः भवति सः वस्तुनिष्ठः भवेत्। तत् कथारूपेण वा ग्रन्थरूपेण वा भवितुं नार्हति। अनन्तरं तस्य शोधप्रबन्धाय ग्रन्थाकारं दातुं विश्वविद्यालयः अनुमन्यते चेत्, विश्वविद्यालयः अङ्गीकरोति चेत् भवन्तः कर्तुं शक्नुवन्ति। परन्तु यद् एकवारं शोधप्रबन्धः मण्डितः चेत् सः शोधप्रबन्धः पूर्णरूपेण विश्वविद्यालयाधीनः भवति। तद्विषये भवन्तः ग्रन्थादिकं स्वेच्छया व्यक्तिगतरूपेण वा कर्तुं न शक्नुवन्ति, अपराधः भविष्यति, दण्डिताः अपि भविष्यन्ति। तादृशं कार्यम् अस्माभिः न करणीयं भवति। हरि ओम्। हरि ओम्। श्रूयते खलु? श्रूयते। अनन्तरं संस्कृतस्य महिमवर्णनाय स्वशास्त्रस्य उत्कृष्टत्व मात्रख्यापनाय वा भूमिकाखण्डः न व्ययीकर्तव्यः। भूमिकाभागे केवलं आलोक्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नम् इति स्वशास्त्रं स्वशास्त्रस्य महिमवर्णनम् अधिकं न करणीयं। तत् भूमिकाखण्डः तदर्थमेव न व्ययीकर्तव्यः। यथा मासानां मार्गशीर्षोऽहम् इति उच्यते किल, तद्वदेव सत्सु बहुविधेषु मार्गदर्शकेषु शोधप्रबन्धस्य मार्गदर्शकः उत्कृष्टः। आपका जो गाइड होते हैं
उत्कृष्ट होते हैं, उनका निर्णय ही अंतिम निर्णय होता है। इसलिए मार्गदर्शकस्य वचनमेव अंतिमं वचनं भवति। तेषां वचनं श्रुत्वा तेषां पूर्वानुमतिं स्वीकृत्य एव पीठिकाभागः भवद्भिः एतद् किमुच्यते, कश्चन यूट्यूब मध्ये अपि लभ्यते, क्वचित् एतस्य सॉफ्ट कॉपी अहमपि दातुं शक्नोमि। ये इदानीं सम्पर्कं कर्तुं न शक्ताः ते कालान्तरे अपि द्रष्टुं शक्नुवन्ति। शोधप्रबन्धान्तर्गते भागे तन्नाम भूमिका भागे परीक्षकाणां दृष्टिः सर्वादौ निपतति। सामान्यतः शोधप्रबन्धम् उद्घाट्य प्रथमपुटे किं लिखितम् इति सः अवश्यं परीक्षकः अवश्यं पश्यति। अतः तत्र दोषाः न स्युः। भाषा दृष्ट्या, विषय दृष्ट्या, शैली दृष्ट्या च परिष्कृतं भवेत् प्रथमं पुटम्, अथवा पीठिका अत्यन्तं परिष्कृता भवेत्। एतत् प्रधानं भवति। भूमिकायाम् अप्रस्तुतविचाराः देवद्विजगुरु प्राज्ञानां वर्णनादिकं वा नैव कर्तव्यम्। सामान्यतः वयं स्तुतिप्रियाः संस्कृतज्ञाः, तर्हि तत्तु केवलं प्रथमपुटेषु तत् पेज् नम्बर् रूपेण गणना न भवति, एक्स्ट्रा भवति। तत्सर्वं भवतु, तत्र पुटद्वयम् अस्माभिः गुरुपरम्परायाः वर्णनम् इत्यादिकम् अस्माभिः कर्तुं शक्यते, परन्तु अग्रे तद् न करणीयम्। भूमिकायाम् अप्रस्तुतविचाराः देवद्विजगुरुप्राज्ञानां वर्णनादिकं वा नैव कर्तव्यम्। अनन्तरं वेल् बिगन् इस् हाफ् डन् इति उच्यते किल। तत्र आरम्भः, यदि उत्तमः आरम्भः अस्माभिः क्रियते तत् अर्धं कार्यं सम्पन्नम् इत्येव अर्थः। तर्हि भूमिका अत्यन्तं व्यवस्थितरूपेण अस्माभिः लिखिता इत्युक्ते अस्माकं कार्यम् अर्धं सफलम् इत्येव, अर्धं शोधप्रबन्धस्य अर्धं कार्यं सुसम्पन्नम् इत्येव अर्थः। तर्हि कदाचित् एवं भवति, पीठिकाभागः अत्यन्तं दीर्घः, अनन्तरं अग्रे ये अध्यायाः सन्ति, मुख्याः अध्यायाः ये सन्ति ते न्यूनाः भवन्ति चेदपि कष्टं भवति। अहं स्मरामि, कदाचित् एवमपि भवति स्म अध्ययनकाले प्रतियोगितासु। इदानीं साहित्यं चेत् साहित्ये अस्माकं पीठिका रेडिमेड् भवति स्म, व्याकरणे चेत् व्याकरणे पीठिका रेडि एव भवति। यद्यपि पुत्रपुत्रादीति पटपुत्रं व्याकरणम् इति आरभते, अथवा तत्र भाष्यस्य कानिचन वचनानि स्वीकृत्य आरम्भं करोति, परन्तु यदा विषयः तत्र दीयते तत्र यदा आगच्छति पीठिका तु निमेषद्वयं भवितुमर्हति, 5 निमेषाः भवन्ति, क्वचित् 10 निमेषाः भवन्ति प्रतियोगितायां। तदानीं तत्र आरम्भगुर्वी क्षयिणीक्रमेण इति स्थितिः भवति, तद्वत् न भवेत्। अतः प्रथमपीठिकाभागे अत्यधिकं लिखितम् अग्रे किमपि नास्ति इति न भवेत्। भूमिका ज्ञातात् अज्ञातं प्रति, स्थूलात् सूक्ष्मं प्रति, संश्लेषणात् विश्लेषणं प्रति इत्यादीनि सूत्राणि अवलम्ब्यैव सज्जीकर्तव्या। एतानि सूत्राणि इति उच्यन्ते। सामान्यतः शिक्षणसूत्राणि इति अत्रापि अस्ति। सामान्यतः शास्त्रेष्वपि एषैव परम्परा वर्तते। शब्दाः न वर्तन्ते, मैक्सिमस् आफ् टीचिंग इति नोच्यते तत्र, परन्तु तत्रापि न्यायाः वर्तन्ते। तर्हि तेषाम् अनुसरणम् अस्माभिः कर्तव्यं भवति। ज्ञातात् अज्ञातं प्रति इति झटित्येव नूतनः विषयः अस्माभिः प्रस्तुतीकर्तुं नैव शक्यते। अहं चिन्तयामि एतेषु विषयेषु प्रायः एकैकस्य शास्त्रस्य यदा विषयः आगच्छति तदानीं सब्जेक्ट् एक्स्पर्ट् ये भवन्ति ते क्वचित् वक्तुमपि शक्नुवन्ति, कुत्र कुत्र स्खलन्ति अनुसन्धातारः इत्यत्र ते विवरितुं शक्नुवन्ति। अनन्तरम् एवं विषयत्रयम् अद्य यदुक्तम् अनुसन्धानस्य विषयचयनं वा भवतु, अध्यायविभजनं वा भवतु, भूमिकालेखनं वा भवतु, एतत् त्रितयम् इति उच्यते, त्रयाणां समुदायः। तर्हि एतत् त्रयाणां समुदायः भवति, अलग अलग नहीं है, ये तीनों मिलजुल के रहते हैं। इन तीनों विषय में, इन तीनों में समन्वय भी होना चाहिए, इन तीनों के ऊपर आपको ध्यान भी देना चाहिए इति उक्त्वा अहं मम तत्र
व्याख्यानम् अत्रैव परिसमापयामि। ये केऽपि सन्देहाः सन्ति, इतोपि 8 निमेषाः सन्ति, सन्देहान् प्रष्टुं ते प्रभवन्तु। एवं कस्यचिदपि सन्देहः अथवा जिज्ञासा अस्ति चेत् सः हस्तम् उन्नयेत्। अहं अन्म्यूट् करिष्यामि। कश्चित् दीपकः किमपि पृच्छति वा? सर्वेपि छिन्न संशयाः सन्ति। आचार्याणाम् इयं कक्षा अत्यन्तं रमणीया अभूत्। किञ्चित् उच्चैः। कश्चित् पृच्छति वा? नास्ति नास्ति। एवं अवगतं वा न वा इति? हरि ओम्। आमां श्रूयते श्रूयते। न न न, अवगतं वा नावगतं वा इति अहं कथं वेत्तुं शक्नोमि? इदानीं सर्वेभ्यः अवसरः अस्ति, सर्वेपि वक्तुं पारयन्ति। सर्वे इदानीम् अन्म्यूट् सन्ति। अवगतम्। अवगतम्। राजेश इति लिखति अवगतम्। एवम् अस्तु, तर्हि आचार्येभ्यः धन्यवादाः प्रदीयन्ते। ते अत्र आगत्य अस्मभ्यम् अमूल्यं समयं दत्तवन्तः। अतः आचार्येभ्यः मुहुर्मुहुः धन्यवादाः करोमि। आचार्याणां पुनरपि सप्तमदिनाङ्के कक्षा भविष्यति, तदानीं वयं पुनः मिलामः। तावत्पर्यन्तं सर्वेषामपि मङ्गलं भवतु। आचार्ये यदपि अध्यापितमस्ति तस्य यूट्यूब् मध्ये अस्माभिः स्थाप्यते, पुनः ततः अपि श्रोतुं पारयन्ति। अचिरमेव तद् स्थाप्यते। एवं तर्हि आचार्याणां कृते पुण्येन धन्यवादान् समर्प्य विरमामि।